नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परम पूज्यानां श्री काशी विश्वेश्वर स्वरूपाणां सर्वतंत्र स्वतंत्राणां अस्मत् गुरुचरणानां चरणारविंदयोः साष्टांगं प्रणिपत्य पूज्यानां पूतान्तःकरणानां परम छात्र हितैषिणाम् अध्यापनैक व्रतानां स्वामी चरणानां चरणारविंदयोश्च सश्रद्धं प्रणिपत्य विदुषश्च प्रणम्य अद्यतनं व्याख्यानम् आरभ्यते। अद्यतन व्याख्यानस्य प्रथमा कोटिः अस्ति यत् एतत् संज्ञा फलभूत इतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इति स्वीकारे। एधां चक्रे इत्यत्र एधाम इत्यस्य अर्थवत्वाभावात् प्रातिपदिकत्वं न स्यात्। कथं प्रातिपदिकत्वम् इष्यते इति ह्यस्तने व्याख्याने निरूपितमासीत्। पदत्व सिद्ध्यर्थं प्रातिपदिकत्वम् अपेक्षते। पदत्वञ्च वापदान्तस्य इति सूत्रेण विकल्पेन परसवर्ण सिद्ध्यर्थम् एवञ्च अतिंगन्तात् परं तिंगन्तं निहन्यते इत्यर्थकेन तिंग तिंगः इति सूत्रेण निघात स्वर सिद्ध्यर्थं पदत्वम् अपेक्षते। इदानीं परंपरया अर्थ निबन्धनं पदत्वं न स्यात्। कथं? यतोहि यस्य प्रातिपदिक संज्ञा चिकीर्षिता वर्तते तत् एतत् पदेन ग्राह्यम्। एवञ्च एधाम इति मान्तस्य प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। तर्हि एधाम इत्यस्य प्रातिपदिक संज्ञा फलभूतः प्रत्ययः उत्पत्स्यमान स्वादि प्रत्ययः तदितर चक्रे इति तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वम् एधाम इत्यस्य वर्तते इति कृत्वा एतत् संज्ञा फलभूतेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्व रूपस्यार्थवत्वस्य एधाम इत्यत्रासत्वेन तस्य प्रातिपदिक संज्ञा न स्यात्। प्रातिपदिक संज्ञायाः अभावे सुप्रत्ययस्य अनुत्पत्त्या सुप्तिङन्तं पदम् इति सूत्रेण पद संज्ञा न स्यात्। पद संज्ञायाः अभावे वापदान्तस्य इति सूत्रेण विकल्पेन परसवर्णः न स्यात्।
एवञ्च तिङ् तिङः इति सूत्रेण निघातः स्वरः न सिद्धेत्। अतः एधाम् इत्यत्र अर्थवत्वं वक्तव्यं निघात स्वर सिद्ध्यर्थं वा पदान्तस्य इति सूत्रेण परसवर्ण सिद्ध्यर्थं च। तत्र सिद्धान्ती वदति इति प्रथमायाः कोटेः समाधानं यत् अत्र पदेतरत्वमपि लक्षणे निवेश्यते, तथा च लक्षणस्वरूपं भवति एतत् संज्ञा फलभूतेतरः यः पदेतरः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। एवञ्च इदानीम् एधान् चक्रे इति प्रयोग घटक एधाम् इत्यत्र अर्थवत्वं सेत्स्यति, यतोहि एतत् संज्ञा फलभूतः प्रत्ययः उत्पत्स्यमान सुप्रत्ययः तदितरः तदितरत् पदं चक्रे इति पदम्। तदितरः घटपटादिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं वर्तते इति कृत्वा एधाम् इत्यत्र अर्थवत्वम् आगतम्। तथा च अर्थवत्व निबंधना प्रातिपदिक संज्ञा भविष्यति, प्रातिपदिकत्वाच्च सुबुत्पत्तिः एवञ्च सुबन्ततदादित्वात् सुप्तिङन्तं पदम् इति सूत्रेण पदसंज्ञा, पदसंज्ञायां जातायां वा पदान्तस्य इति सूत्रेण विकल्पेन परसवर्णः अथ च तिङ् तिङः इति सूत्रेण निघातस्वरः अपि भविष्यति इति कृत्वा न दोषः। द्वितीया कोटिः किन्तु पदेतरत्वस्य निवेशे मूल ग्रन्थासंगतिः, यतोहि यदा नागेश भट्टैः एतत् संज्ञा फलभूत विभक्तीतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वं विवक्षितं, तदा एतेषान्नये प्रत्यय पर्युदासः न कर्तव्यः भवति इत्यभिप्रायेण प्रत्यय पर्युदासः विफलः इति शेखर ग्रन्थे उक्तम्। किन्तु इदानीं तस्य ग्रन्थस्य असंगतिः स्यात्, यतोहि एतादृश अर्थवत्वस्य प्रत्ययेपि सत्वेन तस्य प्रातिपदिक संज्ञा निवारणार्थं प्रत्यय पर्युदासः आवश्यकः। तथा हि रामेषु इत्यत्र सप्तमी बहुवचन संज्ञकस्य सुप्रत्ययस्य प्रातिपदिक संज्ञा चिकीर्षिता, एवञ्च रामेषु इत्यत्र पूर्वं कथं कृत्वा वारणं क्रियते स्म इति एकवारं केवलं स्मरणाय उच्यते। यत् सु इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता आसीत्, तत् फलभूतः प्रत्ययः उत्पत्स्यमान स्वादि प्रत्ययः तदितर भवति स्म राम इति प्रकृतिः। तत्समभिव्यहारापेक्षया एव सु इत्यस्य लोके अर्थ विषयक बोधजनकत्वम् आसीत्। प्रकृति समभिव्यहारानपेक्षया सु इत्यस्य लोके अर्थ विषयक बोधजनकत्वाभावात् तत्र अर्थवत्वाभावेन प्रातिपदिक संज्ञा न भवति स्म। इदानीं स्यात्, यतोहि समभिव्याहृत पदार्थे
पदेतरत्वं निवेशितं एधाञ्चक्रे इत्यत्र दोषवारणाय। एवञ्च रामेषु इत्यत्र सप्तमी बहुवचन संज्ञक सुप्रत्यये परतः प्रकृतिभागस्य राम इत्यस्य स्वादिस्व सर्वनाम स्थानेषु इति सूत्रेण पदसंज्ञा वर्तते। तथा च एतत् संज्ञा फलभूतः प्रत्ययः उत्पत्स्यमान सुप्रत्ययः। अधुना एतस्य इत्युक्ते रामेषु घटकषु इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता। अतः एतत् पदेन रामेषु घटकसु प्रत्ययः ग्राह्यः। तर्हि एतस्य सोः इत्यस्य प्रातिपदिक संज्ञा तत्फलभूतः उत्पत्स्यमान सुप्रत्ययः तदितर यत्पदम् इत्युक्ते अधुना घटादि पदमेव ग्रहीतुं शक्यते। पदेतरत्वं राम शब्दे हरि शब्दे वा सप्तमी बहुवचन संज्ञक प्रत्यय प्रकृति भागे राम इत्यत्र हरि इत्यत्र वा पदेतरत्वं न वर्तते। अतः पदेतरत्वा भावात् एतत् संज्ञा फलभूतेतरः यः प्रत्ययेतरत् पदम् इत्यनेन घटादिः एव ग्राह्यः तत्समभिव्यहारानपेक्षया लोके अर्थविषयक बोधजनकत्वम् अस्ति। तस्मात् सु इत्यत्रापि अर्थवत्वं समागतम्। अतः तस्य प्रातिपदिक संज्ञा स्यात् इति सिद्धांती पूर्वपक्षी पूर्वपक्षं करोति। इयं द्वितीया कोटिः। अस्य पूर्वपक्षस्य निरासाय सिद्धांती अग्रे पदेतरत्वम् इत्यत्र पदशब्देन सुप्तिङ्गन्तं पदम् इति शास्त्रविहित पदमेव ग्राह्यम् इति वक्ष्यति। तदा अत्र दोषः वारयितुं शक्यते। एकवारं दोषं वारयित्वा तदनन्तरम् आवान्तर पूर्वपक्षं करिष्यामि। तदा सिद्धांती वदति यत् अस्माभिः लक्षणे पदेतरत्वं निवेशितं तत्र भेद प्रतियोगी भूतं पदं न सामान्यम् अपितु सुप्तिङ्गन्तं पदम् इति सूत्रेण विहित पद संज्ञकमेव गृह्यते। तथा च रामेषु इत्यत्र हरिषु इत्यत्र वा यद्यपि प्रकृति भागस्य पद संज्ञा वर्तते किंतु सा पद संज्ञा स्वादिषु सर्वनाम स्थानेषु इति सूत्रेण विहिता अस्ति। सुप्तिङ्गन्तं पदम् इति सूत्रेण पद संज्ञा न विहिता। तथा च एतत् संज्ञा फलभूतेतर यः पदेतरः इत्यनेन सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इति लक्षणं पर्यवसितम्। अयम् अभिप्रायः यत् पदेतर इत्यत्र यत् पदं वर्तते तत् सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पदमेव ग्राह्यं, पद संज्ञकमेव ग्राह्यं। तथा च इदानीं पद इत्यस्य स्थाने सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञक इति योजनीयं। तथा च लक्षणस्वरूपं भवति एतत् संज्ञा फलभूतेतरः यः
सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरः तत्समभिव्यहारान अपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् तथा च इदानीं रामेषु हरिषु इत्यत्र वा सोः अर्थवत्वं न वर्तते। कथं? सु इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता, अतः एतत् पदेन सु इत्यस्य ग्रहणं। तत् फलभूतः प्रत्ययः उत्पत्स्यमान सुप्रत्ययः तदितरः अथ च सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरः यः घटादिः तत् इदानीं ग्रहीतुं न शक्यते। यतोहि अधुना सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतर शब्देन प्रकृति भागस्यापि ग्रहणं कर्तुं शक्यते। यतोहि प्रकृति भागस्य सुप्तिंगन्तं पदम इति शास्त्रेण पद संज्ञा न विहिता। सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरत्वं कुत्र न स्थास्यति? यत्र सुप्तिंगन्तं पदम इति शास्त्रेण पद संज्ञा वर्तते तत्रैव न स्थास्यति। यत्र तु स्वादिस्व सर्वनाम स्थानेषु इति शास्त्रेण पद संज्ञा वर्तते तत्र तु सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरत्वं स्थास्यति। एवंच एतत् संज्ञा फलभूतः उत्पत्स्यमान सु प्रत्ययः तदितरत्वं प्रकृति भागे वर्तते। एवंच सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरत्वमपि प्रकृति भागे वर्तते। तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वं सोः अस्ति। एतत् संज्ञा फलभूत इतर पद संज्ञक सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतर समभिव्यहारान अपेक्षया लोके अर्थ विषयक बोधजनकत्वं सु इत्यत्र नास्ति। अतः तस्य प्रातिपदिक संज्ञायाः आपत्तिः न वर्तते। अतः प्रत्यय पर्युदासः विफल एव इति सिद्धान्तीनाम् आशयः। तत्र पूर्वपक्षी पुनः आशंकते यत् एतत् संज्ञा फलभूतेतरः यः सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरः तत्समभिव्यहारान अपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। अत्र सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरत्वं लक्षणे निविष्टं वर्तते। तर्हि इतर शब्दस्य अर्थः भेदः। तथा च सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतर इत्यस्य सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञक प्रतियोगिक भेदः अयम् अर्थः। एवंच इदानीम् अयं भेदः अत्र प्रकृति भागे अस्ति। तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इति भवद्भिः उच्यते। अतः अत्र सुप्रत्यये अर्थवत्वाभावात् प्रातिपदिक संज्ञा न भवति। परं एधान चक्रे इत्यत्रैव दोषः। कथं? अधुना पूर्वं दोषः कथं नासीत् इति सिद्धान्ती कथं निरूपयति स्म यत् एतत् एधाम इत्यस्य प्रातिपदिक संज्ञा चिकीर्ष्यते
चिकीर्षिता वर्तते तत्फलभूतः प्रत्ययः उत्पत्स्यमान सुप्रत्ययः तत्प्रतियोगिक भेदः चक्रे इत्यत्र वर्तते। एवंच यद्यपि अस्ति चक्रे इत्यत्र यद्यपि वर्तते किंतु सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञक प्रतियोगिक भेदः चक्रे इत्यत्र नास्ति। यतोहि चक्रे इत्यस्य सुप्तिंगन्तं पदम् इति शास्त्रेण पद संज्ञा विहिता एव वर्तते। अतः सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञक प्रतियोगिक भेदस्य चक्रे इत्यत्र असत्वात् तदितर पद संज्ञकेतर शब्देन चक्रे इत्यस्य ग्रहणं कर्तुं न शक्यते अपितु उदासीनस्य घटपटादेरेव ग्रहणं कर्तव्यं। तत्समभिव्यहारानपेक्षया एव लोके अर्थ विषयक बोधजनकत्वं एधाम इत्यत्र अस्ति। अतः अर्थवत्वं समागतम् इति सिद्धान्ती चिन्तयति स्म। अधुना पूर्वपक्षी तृतीयां कोटिम् अत्र करोति यत् एतत् संज्ञा फलभूतेतरः यः सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इति लक्षण स्वीकारेपि एधाम इत्यत्र अर्थवत्वानुपपत्तिः तदवस्था। तथा हि एधाम इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। अतः एतत् पदेन एधाम इत्यस्य ग्रहणं। तर्हि एतस्य एधाम इत्यस्य प्रातिपदिक संज्ञा तत् फलभूतः प्रत्ययः उत्पत्स्यमान सुप्रत्ययः तदियेतरत्वं चक्रे इत्यत्र वर्तते। एवंच सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरत्वम् अपि अस्ति। यतोहि अत्र सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञक प्रतियोगिक भेद शब्देन प्रातिपदिकं सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञकम् एतद् उभयन्न इति उभयाभावः गृह्यते। उभयाभाव इत्युक्ते उभय भेदः। प्रातिपदिकं सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञकम् एतद् उभयन्न अयं भेदः उभय भेदः। एवंच उभय भेदस्य केवलान्वयित्वात् अयं भेदः सर्वत्र स्थास्यति। तथा च यतोहि केवलान्वयित्वन्नाम सर्वत्र विद्यमानत्वं केवलान्वयित्वं। तथा च चक्रे इत्यत्र एतत् संज्ञा फलभूत उत्पत्स्यमान सुप्रत्ययेतरत्वमपि अस्ति। तथा च प्रातिपदिकं सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञकम् एतद् उभयन्न इति उभय भेदोपि अस्ति। तथा च तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वस्य एधाम इत्यत्र सत्वेन अर्थवत्वानुपपत्तिः। तस्य समाधानार्थं सिद्धांती वदति यत् अस्माभिः अधुना यः उभय भेदः गृहीतः तस्य उभय भेदस्य प्रतियोगी कः वर्तते? प्रातिपदिकं सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञकम् एतत् उभयमपि प्रतियोगी वर्तते। तर्हि उभयाभावस्य प्रतियोगिता उभयस्मिन् अस्ति। प्रातिपदिके
सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञके इति उभयत्रापि प्रतियोगिता वर्तते। एवंच भेदीय प्रतियोगिता उभयत्वावच्छिन्ना अस्ति। सिद्धांतीनां भेदीय प्रतियोगिता सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वावच्छिन्ना एव प्रतियोगिता विवक्षिता आसीत्। किंतु पूर्व पक्षी उभय भेदम आदाय अत्र दोषः दत्तः। किमर्थं? यतोहि उभय भेदस्य प्रतियोगी यदि प्रातिपदिकम् अस्ति, सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकम् अस्ति, तर्हि प्रतियोगिता कुत्र कुत्र आगता? प्रातिपदिके सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञके च। प्रतियोगितावच्छेदको धर्मः प्रातिपदिकत्वं सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वं। तर्हि उभय भेदः सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वावच्छिन्न प्रतियोगिताकः भवत्येव इति कृत्वा उभय भेदस्यापि सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वावच्छिन्न प्रतियोगिताकत्वेन उभय भेदमादाय एधाम इत्यत्र अर्थवत्वानुपपत्तिः दत्ता। तत्र अत्र दोषवारणाय सिद्धांती भेदे सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वावच्छिन्न मात्र प्रतियोगिताकत्वं भेदे निवेश्यते। तथा च इदानीं लक्षणस्वरूपं भवति एतत् संज्ञा फलभूतेतरः यः सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वावच्छिन्न मात्र प्रतियोगिताकः भेदः तादृश भेदवत् समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। तथा च इदानीम् असंभवः, यतोहि सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वावच्छिन्न मात्र प्रतियोगिताक भेद इत्यस्य अर्थः यत् प्रतियोगिता वच्छेदकः यः सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वं तत्र उभय भेदः पुनः सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्व घटत्व उभय भेदः अस्ति इति कृत्वा इतर अन्य योग व्यवच्छेदार्थक मात्र शब्द बोध्य इतर शब्देन सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्वम् अपि ग्रहीतुं शक्यते। तथा च राम इत्यस्यापि प्रातिपदिकत्वं न स्यात्, यतोहि राम इत्यस्य प्रातिपदिक संज्ञा अपेक्षिता। तत्फल भूतः प्रत्ययः उत्पत्स्यमान सुप्रत्ययः तदितरः सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकत्व मात्र प्रतियोगिताक भेद पदेन प्रकृति प्रतियोगिताक भेदवत् पदेन प्रकृति मात्रस्यापि ग्रहणात्
तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वस्य सत्त्वेन कुत्रापि अर्थवत्वं न स्यात् इति कृत्वा दोषः तदवस्थः। तदुपरि सिद्धान्ती वदति यत् भेदीय प्रतियोगितायां उभयावृत्तित्वं निवेश्यते। अत्र भेदपदेन उभयावृत्ति प्रतियोगिताक भेद एव विवक्षितः। उभयावृत्ति प्रतियोगिताक भेद इत्यस्य अर्थः या प्रतियोगिता उभयस्मिन् न तिष्ठति सा एव प्रतियोगिता उभयावृत्ति। तादृश प्रतियोगिताक भेद एव अत्र भेदपदेन विवक्षितः वर्तते। उत्तम जी, उत्तम जी, महोदय श्रूयते श्रूयते महोदय। उभय भेदमादाय दोषः दत्तः आसीत्। तत्र मात्रपद निवेशेन सिद्धान्तिना वारणं कृतं तृतीयायां कोटौ। तदा पुनः असंभवः पूर्वपक्षिणा दत्तः। तदा इदानीं सिद्धान्तिना भेदीय प्रतियोगितायाम् उभयावृत्तित्वं निवेश्यते। इदानीम् उभय भेदमादाय दोषः दातुं न शक्यते, यतोहि सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञक प्रतियोगिक भेदः कीदृशः विवक्षितः? उभयावृत्ति प्रतियोगिताक भेद एव। उभयावृत्ति प्रतियोगिताक भेदः उभय भेदः न भवति, यतोहि प्रातिपदिकं सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकम् एतद् उभयन्न। यदा एतादृश प्रतीति साक्षिकः उभय भेदः गृह्यते तदा उभय भेदस्य प्रतियोगिता कुत्र अस्ति? उभयस्मिन्। उभय भेदस्य प्रतियोगिता कुत्र वर्तते? प्रातिपदिक सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञको भयस्मिन्। तर्हि इयं प्रतियोगिता उभयस्मिन् अस्ति इति कृत्वा उभय भेदः उभय वृत्ति प्रतियोगिताक भेदः। अस्माकं कीदृशः भेदः विवक्षितः वर्तते? उभय अवृत्ति प्रतियोगिताक भेदः। अतः उभयावृत्ति प्रतियोगिताक भेद शब्देन केवलं सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञक प्रतियोगिक भेद एव ग्रहीतुं शक्यते, उभय भेदः ग्रहीतुं न शक्यते। तथा च इदानीम् एधाञ्चक्रे इत्यत्र न दोषः, यतोहि एतत् संज्ञा फलभूतेतरः यः सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः घटादिः तत्समभिव्यहारानपेक्षया एव एधाम् इत्यस्य लोके अर्थ विषयक बोधजनकत्वम् अस्ति। इदानीं सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतर शब्देन चक्रे इत्यस्य ग्रहणं कर्तुं न शक्यते, यतोहि सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकत्वस्य चक्रे इत्यत्र सत्त्वेन तत्प्रतियोगिक भेदः चक्रे इत्यत्र बोधयितुं न शक्यते, भेदस्य प्रतियोगितावच्छेदकेन साकं विरोधात्। अतः एधाञ्चक्रे इत्यत्र न दोषः, प्रत्यय पर्युदासश्च विफलः। तदा पूर्वपक्षी पंचमीं कोटिं करोति। यत् एवं उच्यमानेपि प्रत्यय पर्युदासः विफल एव। कथं? परमहरिषु इति प्रयोग घटक सप्तमी बहुवचन संज्ञके
सुप्रत्यये अर्थवत्वं स्यात्। तस्य प्रातिपदिक संज्ञा वारणार्थं प्रत्यय पर्युदासः आवश्यकः। कथं दोषः स्यात्? तदर्थं लक्षणं स्मर्तव्यं भवति। लक्षणम् इदानीं पर्यन्तं किं जातं? यदि लक्षणं न स्मर्यते चेत् लक्षणं बहु लम्बायमानं भविष्यति, तदा सर्वे विषयाः बुद्धौ नागमिष्यन्ति। लक्षणम् इदानीं किं जातम्? एतत् संज्ञा फलभूतेतरः यः सुप्तिङन्तं पदम् इति शास्त्रविहित पदसंज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थविषयक बोधजनकत्वम् अर्थवत्वम् इति लक्षणं जातम्। तदा आचार्य पुनः एकवारं कथयतु लक्षणं सम्पूर्णम्। एतत् संज्ञा फलभूतेतरः यः सुप्तिङन्तं पदम् इति शास्त्रविहित पदसंज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थविषयक बोधजनकत्वम् अर्थवत्वम्। अस्तु अस्तु, अवगतम्? हाँ अवगतम्। इदानीं परमहरिषु इत्यत्र सोः अर्थवत्वापत्तिः। कथं? यतोहि परमहरिषु घटकसु इत्यस्य अर्थवत्वं चिकीर्षितं वर्तते। तर्हि एतत् शब्देन परमहरिषु घटकसु प्रत्ययः ग्राह्यः। अत्र परमश्चासौ हरिश्च इति परमहरिः, तेषु परमहरिषु। अत्र किञ्चित् प्रक्रियाम् अवगच्छन्तु, तदा लक्षणसमन्वये क्लेशः न स्यात्। परमश्चासौ हरिश्च इति परमहरिः, तेषु परमहरिषु। अत्र पश्यन्तु, अन्तरवर्तिनीं विभक्तिम् आश्रित्य परम इत्यस्यापि सुप्तिङन्तं पदमिति शास्त्रेण पदत्वमस्ति। हरि इत्यस्यापि सुप्तिङन्तं पदमिति शास्त्रेण पदत्वं वर्तते। परम हरि इत्यस्य स्वादिस्व सर्वनाम स्थानेषु इति शास्त्रेण पदत्वम् अस्ति। राहुल जी, हाँ हाँ श्रूयते। परम हरिषु इत्यत्र कस्य कस्य पदत्वम् अस्ति इति किञ्चित् विचारयन्तु। हाँ अन्तरवर्तिनीं विभक्तिम् आश्रित्य सुप्तिङन्तं पदम् इति शास्त्रेण परम इत्यस्य पदत्वम् अस्ति न वा? अस्ति। हरि इत्यस्य वर्तते न वा? वर्तते पदसंज्ञा। पदसंज्ञा सुप्तिङन्तं पदम् इति शास्त्रेण पदसंज्ञा। हाँ। एवंच परम हरि इत्यस्य स्वादिस्व सर्वनाम स्थानेषु इति सूत्रेण पदसंज्ञा अस्ति न वा? अस्ति। अस्ति। तर्हि परमहरिषु इत्यस्यापि वर्तते। परमहरिषु इत्यस्यापि पदसंज्ञा वर्तते। सुप्तिगन्तं पदम्। परमहरिषु इत्यत्र तु अस्ति। अधुना परमहरिषु इति प्रयोगे सोः अर्थवत्वम् उच्यते। परमहरिषु इत्यत्र तु अस्त्येव, तत्र न क्लेशः। तस्य यदि प्रातिपदिक संज्ञा वक्तव्या चेत् प्रत्ययान्त पर्युदासेन वारणं कर्तुं शक्यते खलु? आम् आम् आम्। अतः तत्र तु अर्थवत्वस्य सत्त्वेपि नव्यानान्नयेपि प्रत्ययान्त तदादि पर्युदासः अस्त्येव। आम् आम् आम्। अतः प्रत्ययान्त तदादि पर्युदासेन वारणं कर्तुं शक्यते। आम्। तर्हि परमहरिषु इत्यत्र सोः कथम् अर्थवत्वम्? यतोहि एतस्य परमहरिषु इति प्रयोग घटक सोः इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता, अतः एतत् पदेन तस्य ग्रहणम्। एतत् संज्ञा फलभूतः उत्पत्स्यमान प्रत्ययः स्वादि प्रत्ययः तदितर एवंच सुप्तिङन्तं पदम् इति शास्त्रेण विहित पद संज्ञकः हरि इति अंतर्वर्तिनीं विभक्तिम् आश्रित्य हरि इति तदितरः
घट उदासीन घटादिः तत्समभिव्यहारान् अपेक्षया एव लोके अर्थ विषयक बोधजनकत्वम् अस्ति इति कृत्वा स्वोः अपि अर्थवत्वं स्यात्। तस्य प्रातिपदिक संज्ञा वारणार्थं प्रत्यय पर्युदासः आवश्यकः तथा च एतादृशार्थवत्व स्वीकारे प्रत्यय पर्युदासः विफलः इति शेखर ग्रंथा संगति तदवस्था। अवगतम राहुल जी? आम् आचार्य अवगतम्। उत्तम जी? आं महोदय, आम् अवगतं महोदय। तर्हि तत्र सिद्धांती वदति सत्यं, किंतु परमहरिषु इत्यत्र सुपा अर्थबोधे जननीये परमहरि इति समभिव्यहारस्य कारणत्वम् अस्ति। तर्हि भवद्भिः पदसंज्ञा सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पदसंज्ञकेतर शब्देन उदासीनस्य घटादेः ग्रहणं कृतं, किन्तु इदानीम् एतत् संज्ञा फलभूतेतरः परमहरि इति वर्तते न वा? एतत् संज्ञा फलभूतः प्रत्ययः उत्पत्स्यमान सुप्रत्ययः तदितरः परमहरि इति अस्ति न वा? अस्ति नास्ति इति वदन्तु। अस्ति। अस्ति महोदय, अस्ति। अस्ति। एवञ्च एतत् संज्ञा फलभूतेतरत्वं परमहरि इत्यत्र आगतम्। अथ च सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकः अत्र परम वर्तते, हरि वर्तते। तर्हि पद संज्ञक शब्देन हरि इत्यस्य ग्रहणं, तर्हि तदितरत्वमपि समुदाये वर्तते परमहरि इत्यत्र। यदि पद संज्ञक शब्देन परम इत्यस्य ग्रहणं, तर्हि तदितरत्वमपि अस्ति। अतः सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतर शब्देन परमहरि इत्यस्य ग्रहणात् तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वम् अस्ति, अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं न वर्तते। अतः परमहरिषु इत्यत्र सोः अर्थवत्वं न वर्तते, अर्थवत्वाभावात् प्रातिपदिक संज्ञा न प्राप्ता। अतः तस्य प्रातिपदिक संज्ञा वारणार्थं प्रत्यय पर्युदासः न कर्तव्यः। किंतु यम या कोटि भविष्यति सा षष्ठी कोटि पंचमी वा? षष्ठी। तर्हि गणना कर्तव्या, मम मध्ये मध्ये विस्मरणं भवति। तर्हि षष्ठीं कोटिं करोति पूर्वपक्षी। यत् अस्तु मधुषु अत्रिषु इत्यादौ सोः प्रातिपदिक संज्ञा वारणार्थं प्रत्यय पर्युदासः आवश्यक एव। अर्थात मधुषु अत्रिषु भृगुषु घटक सुप्रत्यये एतत् संज्ञा फलभूतेतरः यः सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्व रूपार्थवत्वस्य सत्वात् तस्य प्रातिपदिक संज्ञा प्राप्ता, तद्वारणार्थं प्रत्यय पर्युदासः आवश्यकः। तदा कथम अस्ति इति किंचित विवेचयामि। अत्रेः अपत्यम् आत्रेयः तेषु अत्रिषु
मधोरपत्यम माधवः तेषु मधुषु। अत्र अत्रि शब्दात् गोत्रापत्यार्थकः अण प्रत्ययः, मधु शब्दात् गोत्रापत्यार्थकः अण प्रत्ययः। तस्य गोत्रापत्यार्थक प्रत्ययस्य अत्रि भृगु कूत्स वसिष्ठ इति सूत्रेण लुक् बहुवचने एवंच अत्रि अण सुप् इत्यवस्थायां गोत्र प्रत्ययार्थकस्य अण प्रत्ययः लुक्। तथा च अत्र यः मधु शब्दः वर्तते, अत्रि शब्दः वर्तते, तस्य अंतरवर्तिनीं विभक्तिम् आश्रित्य सुप्तिङ्गन्तं पदम् इति शास्त्रेण पदसंज्ञा। अतः अत्रिषु मधुषु इत्यत्र सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतर शब्देन प्रकृति भागस्य ग्रहणं कर्तुं न शक्यते। यतोहि अंतरवर्तिनीं विभक्तिम् आश्रित्य प्रकृति भागस्य सुप्तिङ्गन्तं पदम् इति सूत्रेण पद संज्ञा एव अस्ति। यतोहि मधोः अपत्यम् तर्हि मधु नस् अण इति आसीत्। अधुना तद्धितान्त तदादित्वात् प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिकयोः इति सूत्रेण ङसः लुक् वर्तते। तथा च प्रत्यय लोपे प्रत्यय लक्षणम् इति सूत्रेण तस्य स्थाने वद्भावमादाय अत्रि मधु इत्यस्य सुप्तिङ्गन्तं पदम् इति शास्त्रेण पद संज्ञा भविष्यति। अतः सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतर शब्देन अत्रि मधु इत्यादि प्रकृति भागस्य ग्रहणं कर्तुं न शक्यते, अपितु उदासीनस्यैव ग्रहणं कर्तव्यम्। तथा च अत्रिषु मधुषु इत्यत्र एतत् संज्ञा इत्युक्ते सु इत्यस्य प्रातिपदिक संज्ञा तत्फलभूतः उत्पत्स्यमान सुप्रत्ययः तदितरः अथ च सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः किंचित प्रातिपदिकं गृह्यताम्। तत्समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अत्रिषु घटकषु प्रत्ययस्य वर्तते। अतः तत्र अर्थवत्वम् आगतम्। तस्य अर्थवत्वापत्तिवारणाय भवद्भिः आयासः कर्तव्यः। एवंच अर्थवत्वम् अस्ति चेत् प्रातिपदिक संज्ञापि प्राप्नोति। तस्याः प्रातिपदिक संज्ञायाः वारणार्थं प्रत्यय पर्युदासः कर्तव्यः। तदा सिद्धान्ती वदति तस्य समाधानं यत् एतत् संज्ञा फलभूतेतरः यः सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः। अत्र द्वितीयः यः भेदः इत्युक्ते सुप्तिङ्गन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः पद संज्ञक प्रतियोगिक भेदः। तस्य भेदस्य यत् प्रतियोगी पदं तत् तस्मिन् पदे प्रतियोगी भेद प्रतियोगिनी पदे स्वादिषु सर्वनाम स्थानेषु इति सूत्र विहित पदत्वानाश्रयत्वम् अपि विशेषणं दीयते।
द्वितीयः यः भेदः, द्वितीयः भेदः कः मयंक जी? सुप्तिगन्तं पदम इति शास्त्र विहित पद पद पदत्वावच्छिन्न वच्छिन्न पदसंज्ञकेतर। हाँ, सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकेतर, अर्थात सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञक प्रतियोगिक भेदः द्वितीयः भेदः। आचार्य तस्य हाँ आचार्य हाँ अत्र यः संशयः अस्ति तस्य अयं समाधानम् इदं भवितुमर्हति वा? अत्र हाँ अत्र यदुच्यते सुप्तिगन्तं पदम् इति शास्त्रविहित इति उक्तं, तत्र आशयः अस्ति स्वादिषु आसापनवस्थाने इति शास्त्रविहितस्यापि ग्रहणं कर्तव्यमिति पूर्वपक्षिणः आशयः। तत्र केवलं हाँ पदसंज्ञामात्रं यदि उच्यते तत् केनापि सूत्रेण भवतु, सुप्तिगन्तं पदम् इति शास्त्रेण वा भवतु, स्वादिषु आसापनवस्थाने इति सूत्रेण वा भवतु, तथा सति एवं वक्तुं शक्यते वा? हाँ, अतः प्रतियोगिनी स्वादिस्वसर्वनाम स्थानेषु इति शास्त्र विहित पदत्वानाश्रयत्वम् इति विशेषणं दीयते पदे। तथा च लक्षणस्वरूपं किं भवति? स्वादिषु एतत् संज्ञा फलभूतेतरः यः स्वादिषु सर्वनाम स्थानेषु इति शास्त्र विहित पदत्वानाश्रयः पदेतरः तत् समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। पुनः वदामि, एतत् संज्ञा फलभूतेतरः यः स्वादिस्वसर्वनाम स्थानेषु इति शास्त्र विहित पदत्वानाश्रयः सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। अस्मिन् लक्षणे स्वादिस्वसर्वनाम स्थानेषु इति शास्त्र विहित पद संज्ञकत्वानाश्रयत्व पद संज्ञकत्वानाश्रयत्वस्यापि निवेशः कृतः इति विभावयन्तु। तथा च इदानीम् अत्रिषु इत्यत्र न दोषः। कथं? यद्यपि अत्रि शब्दस्य प्रत्यय लक्षणेन अंतरवर्तिनीं विभक्तिम् आश्रित्य सुप्तिंगन्तं पदम् इति शास्त्रेण पद संज्ञा अस्ति, किन्तु तस्य अत्रि शब्दस्य भृगु शब्दस्य मधु शब्दस्य वा स्वादिस्वसर्वनाम स्थानेषु इति सूत्रेण पद संज्ञा अस्ति न वा? राहुल जी, अस्ति अस्ति। यतो हि सप्तमी बहुवचन संज्ञके प्रत्यये परतः अत्रि भृगु मधु इत्यादि प्रकृति भागस्य स्वादिस्वसर्वनाम स्थानेषु इति सूत्रेण पद संज्ञा अस्ति। अतः एतत् संज्ञा फलभूत यः उत्पत्स्यमान सुप्रत्ययः। उत्तम जी, उत्तम जी, भवन्तः न किंचित न किमपि वदन्ति। श्रूयते महोदय, एतत् संज्ञा फलभूतेतरः यः श्रूयते। न श्रूयते, किन्तु दोषः अवगतः न वा? आम्, अत्र अत्रिषु भृगुषु इत्यत्र अधुना समन्वयः दर्शनीयः अस्ति। न दोषः अवगतः न वा? आम् महोदय। या पुनः कथयामि? सम्पूर्णं लक्षणम् एकवारं पुनः कथयतु।
यत् सम्पूर्णं न सप्तमीपदं सम्यक् यत् लक्षणम् संकोचः आगच्छति। न विधेयः। आम्। एतत् संज्ञा फलभूतेतरः यः स्वादिष्वसर्वनामस्थानेषु इति शास्त्रविहितपदत्वानाश्रयः सुप्तिङन्तं पदम् इति शास्त्रविहितपदसंज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थविषयकबोधजनकत्वम् अर्थवत्वम् इति लक्षणं जातम्। आमाम्। यदा पूर्वपक्षी अत्रिषु भृगुषु मधुषु इत्यत्र दोषं ददाति स्म तदानीं स्वादिस्वसर्वनामस्थानेषु इति शास्त्रविहितपदत्वानाश्रयत्वस्य लक्षणे निवेशः नासीत्। आम्। केवलम् एतत् संज्ञा फलभूतेतरः यः सुप्तिङन्तं पदम् इति शास्त्रविहितपदसंज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थविषयकबोधजनकत्वम् अर्थवत्वम् इति लक्षणमासीत्। अस्मिन्नेव लक्षणे अत्रिषु भृगुषु इत्यत्र स्वोः अर्थवत्वापत्तिः। यतोहि एतत् संज्ञा फलभूत उत्पत्स्यमान सुप्रत्ययः तदितरः एवञ्च सुप्तिङन्तं पदम् इति शास्त्रविहितपदसंज्ञकेतरः प्रकृतिभागः न भवितुमर्हति। यतोहि प्रकृतिभागस्य प्रत्ययलक्षणेन लुप्यमान प्रत्ययमादाय सुप्तिङन्तं पदम् इति शास्त्रेण पदसंज्ञा एव अस्ति। पदसंज्ञकेतरत्वम् अत्र न भवितुमर्हति। अतः उदासीनः घटादिग्राह्यः तत्समभिव्यहारानपेक्षया लोके अर्थविषयकबोधजनकत्वस्य हरिषु मधुषु भृगुषु इत्येतत् घटक सु इत्यत्र सत्वेन तस्य अर्थवत्वापत्तिः। अवगतम्? आमां महोदय। एतद् दोषवारणाय लक्षणे स्वादिष्वसर्वनामस्थानेषु इति शास्त्रविहितपदत्वानाश्रयत्वस्यापि निवेशः क्रियते। तथा च लक्षणस्वरूपं भवति एतत् संज्ञा फलभूतेतरः यः स्वादिष्वसर्वनामस्थानेषु इति शास्त्रविहितपदत्वानाश्रयः सुप्तिङन्तं पदम् इति शास्त्रविहितपदसंज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थविषयकबोधजनकत्वम् अर्थवत्वम्। इदानीम् अत्रिषु भृगुषु इत्यत्र सुप्रत्ययस्य यः प्रकृतिभागः अत्रिभृगु इति तत्र स्वादिष्वसर्वनामस्थानेषु इति शास्त्रविहितपदत्वाश्रयत्वमेव अस्ति। पदत्वानाश्रयत्वं न वर्तते। आश्रयत्वम् अस्ति अनाश्रयत्वं वा? आश्रयत्वम् अस्ति महोदय। स्वादिषु सर्वनामस्थानेषु इति स्वादिष्वसर्वनामस्थानेषु इति शास्त्रेण तस्य पदसंज्ञा विहिता वर्तते। अतः अत्रिषु भृगुषु इत्यत्र सुप्रत्ययस्य यः प्रकृतिभागः अत्रि भृगु इति तत्र यद्यपि सुप्तिङन्तं पदम् इति शास्त्रविहित पद संज्ञकेतरत्व नास्ति, अतएव घटादिः गृह्यते स्म। तत्समभिव्यहारानपेक्षया लोके अर्थविषयकबोधजनकत्वम् आसीत् इति कृत्वा दोषः दत्तः। किन्तु
यदा स्वादिष्व सर्वनाम स्थानेषु इति शास्त्र विहित पदत्वानाश्रयत्वस्य निवेशः क्रियते तदा अत्रि भृगु मधु शब्दे स्वादिष्व सर्वनाम स्थानेषु इति शास्त्र विहित पदत्वाश्रयत्वमेव अस्ति, अनाश्रयत्वं न वर्तते। अतः एतत् संज्ञा फलभूत उत्पत्स्यमान सुप्रत्ययः तदितरत्वम् अथ च स्वादिस्व सर्वनाम स्थानेषु इति शास्त्र विहित पदत्वानाश्रय सुप्तिंगन्तं पदम् इति शास्त्र विहित पदसंज्ञकेतरः अत्रीति तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वं वर्तते। अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं नास्ति, अतः सोः अर्थवत्वं नास्ति। तस्मात् तस्य प्रातिपदिक संज्ञायाः वारणार्थं प्रत्यय पर्युदासः न कर्तव्यः, प्रत्यय पर्युदासः विफल एव। अवगतम्? आम् महोदय, आम्। अधुना एधान चक्रे इत्यत्रापि समन्वयः आञ्जस्येन भवति, यतोहि एधाम इत्यत्र अर्थवत्वं सिद्ध्यति, तथा हि एतत् संज्ञा फलभूतेतरः स्वादिस्व सर्वनाम स्थानेषु इति पदत्वानाश्रयः सुप्तिंगन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः घटादिः प्रातिपदिकम् तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् एधाम इत्यस्य वर्तते, अतः तत्र अर्थवत्वम् आगतम् इति कृत्वा सर्वं समञ्जसं न कश्चित् दोषः इति सिद्धान्ती चिन्तयति स्म। किन्तु एवं लक्षणे क्रियमानेपि पंचगव धन घटक पंचगव इत्यत्र अर्थवत्वापत्ति स्यात्। इयं सप्तमी कोटिः। हाँ, पंचगव धनः अत्र पूर्वमपि अस्माभिः किञ्चित् निरूपितमासीत्, अद्य पुनः निरूप्यते। पंचगव धनः, पंचगावः धनानि यस्य इति लौकिक विग्रहवाक्यम्, तथा च धनरूप उत्तर पदे परतः इति पूर्वम् उक्तम् आसीत्। तद्धितार्थोत्तरपदसमाहारे च इति धनशब्दमाश्रित्य पुनः समासः। धन शब्द उत्तर पदे धन शब्दे परतः तद्धितार्थोत्तर पद समाहारे च इति शास्त्रेण तस्य समास संज्ञा तत्पुरुष संज्ञा विधीयते, तथा च तत्पुरुष समास निमित्तकः टच प्रत्ययः भवति। अवादेशे पंचगव इति, एवंच पंचगव इत्यस्य तत्पुरुष संज्ञा, पंचगव धन इत्यस्य बहुव्रीहि संज्ञा इति संक्षेपतः प्रक्रिया वर्तते। अत्र क्षणं विरमन्तु, अहं किञ्चित् चार्जर योजयामि। अत्र श्रूयते? महोदय श्रूयते। हाँ, तर्हि पंचगव धनः इति समास घटक पंचगव इत्यस्य प्रातिपदिक संज्ञा न चिकीर्षिता वर्तते, यतोहि प्रातिपदिक संज्ञा स्यात्, तथा च स्त्रीत्व विवक्षायाम् अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्ययस्य आपत्ति स्यात्। अतः टाप् प्रत्ययः यथा न स्यात् तदर्थं
प्रातिपदिकत्वाभावः वक्तव्यः। प्रातिपदिकत्वा भावसिद्ध्यर्थम् अर्थवत्वाभावः वक्तव्यः इति पूर्वपक्षी कथयति। किन्तु इदानीम् अर्थवत्वं स्यात्, यतोहि अर्थवत्वस्य लक्षणं कृतम् एतत् संज्ञा फलभूतेतरः स्वादिष्वसर्वनामस्थानेषु इति शास्त्रविहितपदत्वानाश्रयः सुप्तिङन्तं पदम् इति शास्त्रविहितपदसंज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थविषयकबोधजनकत्वम् अर्थवत्वम्। इदानीं पंचगव इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। अतः एतस्य पंचगव इत्यस्य प्रातिपदिक संज्ञा तत् फलभूतः प्रत्ययः टाप् प्रत्ययः भवतु सुप्रत्ययो वा यः कश्चन प्रत्ययः तदितरः घटादि वर्तते प्रातिपदिकम्। एवंच स्वादिष्वसर्वनामस्थानेषु इति शास्त्रविहित पदत्वानाश्रयः अपि वर्तते। एवंच सुप्तिङन्तं पदम् इति शास्त्रविहित पदसंज्ञकेतर अपि प्रातिपदिकम् अस्ति। तत्समभिव्यहारानपेक्षया लोके अर्थविषयक बोधजनकत्वं पंचगाव इत्यस्य अस्ति। पंचगाव धन घटक पंचगावः लोके अर्थविषयक बोधं जनयति धन शब्दं समभिव्याहृत्य घटादि समभिव्यहारम् अनपेक्ष्यैव लोके अर्थविषयक बोधं जनयति। तर्हि यः घटादि शब्दः इति किमर्थम् उच्यते? यतोहि घटादि इति प्रातिपदिकं ग्राह्य, अतएव घटादि शब्दः। तथा च घटादि शब्दे एतत् संज्ञा फलभूतेतरत्वमपि अस्ति। स्वादिष्वसर्वनामस्थानेषु इति पदत्वानाश्रयत्वमपि वर्तते। एवंच सुप्तिङन्तं पदम् इति शास्त्रविहित पद संज्ञकेतरत्वमपि अस्ति इति कृत्वा एतत् संज्ञा फलभूतेतरः यः स्वादिस्वसर्वनामस्थानेषु इति पदत्वानाश्रयः सुप्तिङन्तं पदम् इति शास्त्रविहित पदसंज्ञकेतरः घटादिः तत्समभिव्यहारानपेक्षया एव लोके अर्थविषयक बोधजनकत्वं वर्तते। अतः तस्य प्रातिपदिक संज्ञा स्यात्। प्रातिपदिक संज्ञायाम् अजाद्यतश्टाप् इति सूत्रेण टाप् प्रत्ययश्च अत्र स्यात् इति दोषः अत्र। आचार्यः, हाँ, स्त्रीत्व विवक्षायां सत्यामेव टाप् प्रसंगः। हाँ, अत्र तथा विवक्षा वर्तते वा? न, यदि कस्यचित् तथा विवक्षा स्यात् तदा एवम् अवगतम्। विवक्षा नास्ति। विवक्षा यदि न भवति चेत् अजा इत्यत्रापि टाप् न भवति। अजः इति पुंसि एव प्रयोगः क्रियते। किन्तु यदा अजगत स्त्रीत्वं विवक्षितं भवति तदा तु टाप् प्रत्ययः भवति। एवम् एवम् आचार्य। तर्हि पंच गव इत्येतत् गत स्त्रीत्वं यदा विवक्षितं स्यात् तदा तु अजाद्यतश्टाप् इति सूत्रेण टाप् प्रत्ययः स्यादेव। अधुना विभावयन्तु। टाप् प्रत्ययस्य उत्पत्त्यर्थं किम् अपेक्षते? अजन्तं प्रातिपदिकं स्यात्, स्त्रीत्वस्य विवक्षा च स्यात्। केवलम् अजन्तं प्रातिपदिकम् अपेक्षते।
स्त्रीत्वं तु विवक्षितमेव अस्ति, सत्यं। स्त्रीत्वं विवक्षितं वर्तते, केवलम् अत्र अजन्तं प्रातिपदिकं स्यात्। अजन्तत्वमपि अस्ति, अजन्तत्वं तु केनचित् शास्त्रेण न अतिदेष्टव्यं वर्तते, अजन्तत्वमपि अस्ति, केवलम् अर्थवत्वं यदि कथंचित् आगच्छति चेत् प्रातिपदिकत्वं भविष्यति। तर्हि इदानीम् एतत् संज्ञा फलभूतेतरः यः स्वादिष्व सर्वनामस्थानेषु इति सूत्र विहित पदत्वानाश्रयः सुप्तिङन्तं पदम् इति शास्त्र विहित पद संज्ञकेतरः घटादिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अस्ति इति कृत्वा अत्र अर्थवत्वम् आगतं। तस्मात् प्रातिपदिकत्वं स्यात्। प्रातिपदिक निबन्धना च अजाद्यतश्टाप् इति सूत्रेण टाप् स्त्रीत्व प्रातिपदिक निबन्धनः अजाद्यतश्टाप् इति सूत्रेण टाप् प्रत्ययः स्यात्। तद्दोष वारणाय सिद्धान्तिभिः यत् पदत्वं वर्तते स्वादिष्व सर्वनामस्थानेषु इति शास्त्र विहित पदत्वानाश्रयः उच्यते खलु। तर्हि यद्यपि प्रातिपदिके स्वादिष्व सर्वनामस्थानेषु इति शास्त्र विहित पदत्वानाश्रयत्वम् अस्ति, किन्तु सिद्धान्ती कथयति यत् अत्र स्वादिषु सर्वनामस्थानेषु इति पदत्व योग्यत्वानाश्रयः अयम् अर्थः विवक्षितः। पदत्व योग्यत्वानाश्रयः, तर्हि स्वादिषु सर्वनामस्थानेषु इति शास्त्र विहित पदत्व योग्यता प्रातिपदिके अस्ति न वा? अस्ति। योग्यता नाम संभावना। यदि घटादि प्रातिपदिकात् बहुवचन संज्ञकः स्वादि प्रत्ययः सर्वनामस्थान भिन्नः स्यात् तदा स्वादिस्व सर्वनामस्थानेषु इति सूत्रेण तत्र पदत्वं स्यात्। अतः योग्यता पर्यन्तम् अत्रानुधावनं कर्तव्यम्। तस्मात् पंचगावधन इत्यत्र अर्थवत्वापत्तिः दातुं न शक्यते इति स्थूलं समाधानं सिद्धान्ती वदति। तदुपरि पूर्वपक्षी कथयति बहवः तादृशाः शब्दाः वर्तन्ते, ये शब्दाः बहुवचने प्रयुज्यन्ते, अथ च तादृशाः अपि शब्दाः वर्तन्ते ये शब्दाः एकवचने द्विवचने वा प्रयुज्यन्ते। यथा यह एकत्व विशिष्ट, यह अर्थः सर्वदा एकत्व विशिष्ट एव भवति। यथा समवायः, आकाशम। समवायः नाना न वर्तते, समवायस्तु एक एव इति तर्क संग्रहे भवद्भिः अधीतम्। अधुना तादृशः समवायः अत्र यदि एतत् संज्ञा फलभूतेतर स्वादिष्व सर्वनामस्थानेषु इति शास्त्र विहित पदत्वानाश्रय
सुप्तिंगंतम पदम इति शास्त्र विहित पद संज्ञकेतर शब्देन विवक्ष्यते तदा दोषः अस्त्येव। यतोहि समवाये स्वादिश्व सर्वनाम स्थानेषु इति शास्त्र विहित पदत्व योग्यताश्रया आश्रयतापि न वर्तते। समवाय इत्यस्य कदाचिदपि स्वादिश्व सर्वनाम स्थानेषु इति शास्त्रेण पद संज्ञा न भवितुमर्हति। कथम् इति चिन्तयन्तु। अधुना स्वादिस्व सर्वनाम स्थानेषु इति शास्त्रेण पद संज्ञा कदा विधीयते? उत्तम जी। आम महोदय श्रूयते। कदा विधीयते? असर्व स्वादिषु असर्वनाम स्थानेषु परेषु पूर्वस्य पदसंज्ञा विधीयते। तर्हि सु औ जस् अम् औट् इत्यस्य सर्वनाम स्थान संज्ञा वर्तते। ततः भिन्नेषु प्रत्ययेषु परतः तत्र यदि अजादि प्रत्ययः भवति चेत् यचि भम इति सूत्रेण भ संज्ञा। तर्हि पारिशेषात् हलादिषु प्रत्ययेषु परत एव स्वादिस्व सर्वनाम स्थानेषु इति शास्त्रेण पद संज्ञा सिद्ध्यति। एवं खलु? आम्। औट् पर्यन्तं सर्वनाम स्थान संज्ञा, ततः परम् अजादिषु प्रत्ययेषु भसंज्ञा, ततः परं हलादि प्रत्ययेषु पद संज्ञा। पद संज्ञा। तर्हि औटान्तं प्रत्ययं विहाय अर्थात सु औ जस् अम् औट् एतान् प्रत्ययान् विहाय शस् अजादि प्रत्ययः वर्तते, तत्र पद संज्ञा न भविष्यति। टा अजादि प्रत्ययः वर्तते, तत्र पद संज्ञा न भविष्यति। ङे ङसि ङस् ङि ये प्रत्ययाः सन्ति ते अजादि प्रत्ययाः वर्तन्ते, तेषु परतः पद संज्ञा भविष्यति? न भविष्यति। यदि समवायः एकः तर्हि एकत्व विशिष्टार्थवाचकात् समवाय प्रातिपदिकात् एकवचन संज्ञकः प्रत्ययः स्यात्, बहुवचन संज्ञकः प्रत्ययो वा? एकवचन संज्ञकः प्रत्ययः। एकवचन संज्ञकः प्रत्ययः। तर्हि एकवचन संज्ञकः प्रत्ययः, तर्हि तस्मिन् परतः भ संज्ञा स्यात् पद संज्ञा वा? भ संज्ञा स्यात्। अतः समवाय इति प्रकृति भागे स्वादिस्व सर्वनाम स्थानेषु इति शास्त्र विहित पदत्व योग्यताश्रयतापि न वर्तते। आम आचार्य। अतः अधुना एतत् संज्ञा फलभूतेतरः स्वादिस्व सर्वनाम स्थानेषु इति पदत्वानाश्रयः सुप्तिंगन्तं पदम इति शास्त्र विहित पद संज्ञकेतरः समवाय तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अस्त्येव पंचगव इत्यस्य। अतः तस्य अर्थवत्वापत्तिः तदवस्था इति अष्टमी कोटि। मयंक जी, सप्तमी अस्ति अष्टमी वा? अष्टमी कोटि। तर्हि एतद् दोषवारणाय सिद्धांती एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय अधुना कस्याश्चिदपि संज्ञायाः निवेशन न करोति, अपितु एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय पदेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्
विवक्षितम्। पुनः एकवारं वदामि। एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय पदेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इति अर्थवत्वस्य लक्षणं जातम्। इदानीं यस्य प्रातिपदिक संज्ञा चिकीर्षिता पंचगव इत्यत्र तत् स्वपदेन ग्राह्या। तर्हि एकत्र पूर्वं समन्वयं प्रदर्शयामि। एतस्य राम इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। तर्हि एतत् संज्ञा राम इत्यस्य प्रातिपदिक संज्ञा तत्फलभूतेतरः स्ववृत्ति स्वपदेन पुनः राम इत्यस्यैव ग्रहणं स्ववृत्ति अत्र काचित् संज्ञा अस्ति। राम इत्यस्य प्रातिपदिक संज्ञायाः प्राक् शास्त्रेण तस्य काचित् संज्ञा विहिता वर्तते। न विहिता वर्तते। तर्हि स्ववृत्ति संज्ञानाश्रयः पदेतरः यः घटादिः तत्समभिव्यहारानपेक्षया लोके अर्थविषयक बोधजनकत्वम् अस्ति। अतः तत्र अर्थवत्वं सिद्ध्यति। पंच गाव धन घटक पंचगव शब्दे समास संज्ञा वर्तते न वा? वर्तते। यतोहि तद्धितार्थोत्तर पद समाहारे च इति शास्त्रेण यदा तत्पुरुष समासः विहितः तदनन्तरमेव टच प्रत्ययः कृतः अत्र खलु। आम् आचार्य। अतः पंचगव इति स्वपदेन ग्राह्यः। तर्हि पंचगव वृत्ति या तत्पुरुष संज्ञा तस्याः संज्ञायाः आश्रयः एव वर्तते पंचगव इति। स्ववृत्ति संज्ञाश्रय एव अस्ति। अत्र स्ववृत्ति संज्ञानाश्रयः इति विवक्षितं वर्तते। पंचगव इति तु स्ववृत्ति तत्पुरुष संज्ञाश्रय एव वर्तते। तस्य प्रातिपदिक संज्ञा चिकीर्षिता, किन्तु प्रातिपदिक संज्ञायाः प्रागेव पंचगव इत्यस्य तत्पुरुष संज्ञा वर्तते। अतः स स्ववृत्ति संज्ञाश्रय एव अस्ति, संज्ञानाश्रयः न वर्तते। अतः तस्य अर्थवत्वम् आपादयितुं न शक्यते। एवञ्च अर्थवत्व निबन्धना प्रातिपदिक संज्ञापि न भवितुमर्हति। अवगतम्? आं महोदय। मयंक जी? आचार्य। परंतु एतादृशार्थ स्वीकारे कुंभकार इत्यस्य प्रातिपदिक संज्ञा न स्यात्। यतोहि एतत् संज्ञा फलभूतेतरः यः स्ववृत्ति संज्ञानाश्रय पद संज्ञकेतरः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इति लक्षणं कृतं वर्तते। अधुना कुंभकार इत्यस्य शेखरकृता एव, शेखरकृता इत्युक्ते सर्वैरपि वैयाकरणैः प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। अतएव शेखर ग्रंथे कुंभकार शब्दात् ढक् प्रत्यये कुंभकारेय इत्यापद्येत इति अग्रे शेखर ग्रंथे उक्तं वर्तते। अतः ढक् प्रत्यय सिद्ध्यर्थं
प्रातिपदिकत्वम् अपेक्षते। प्रातिपदिक संज्ञा सिद्ध्यर्थं च अर्थवत्वम् अपेक्षते। तच्च अर्थवत्वं न स्यात्। कथं? कुंभं करोति इति लौकिक विग्रहे कुंभ ङस् अण्, अत्र कुंभ इति कर्म वर्तते, अतः कर्तृकर्मणोः कृति इति सूत्रेण क्री अण् इति कृदन्ते परतः षष्ठी विधीयते। तस्मात् कुंभ ङस् क्री अण् इत्यवस्थायां कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा भवति। प्रातिपदिकाव्यवत्वात् सुपः लुग् भवति। एवञ्च कुंभ क्री अ इति स्थिते अचोणिति इति शास्त्रेण वृद्धौ कृतायां उरन रपरः इति शास्त्रेण रपरत्वे कृते वर्ण सम्मेलने कुंभकार इति भवति। पुनः एक देश विकृतम अनन्यवत् इति शास्त्रेण कुंभ ङस् क्री अण् एतद् वृत्ति प्रातिपदिकत्वस्य अतिदेशेन प्रातिपदिक संज्ञा ततः स्वादिः उत्पद्यते इति प्रक्रिया वर्तते। इदानीं आचार्य अत्र हाँ, कृदन्त निबन्धनाया प्रातिपदिक संज्ञा हाँ, सा क्री अण् इत्यस्यैव वर्तते अथवा कुंभ गस् क्री अण् इत्यस्य वा? कुंभ ङस् क्री अण् इत्यस्य। तर्हि अयम् अण् प्रत्ययः क्री धातोः विहितः कुंभ गस् क्री इत्यस्मात् विहितः वा? न, कर्मोपपदात् क्री धातोः विहितः। कर्मण्यण् इति सूत्रस्य उद्देश्यतावच्छेदक कोटौ कर्मणः अपि प्रवेशः वर्तते। एवम् आचार्य। यतोहि कर्मण्युपपदे धातोः अण् प्रत्ययः भवति। अयम् अण् प्रत्ययः यद्यपि धातोः अतः साक्षात् उद्देश्यं भवति धातुः, किन्तु उद्देश्यतावच्छेदक कोटौ कर्मणः अपि प्रवेशः वर्तते। तर्हि कृदन्त तदादि समुदायः कः? अधुना कृदन्त तदादि समुदायः कुंभ ङस् क्री अण् अयं समुदायः। अस्तु। यद्यपि अत्र समासत्वादपि प्रातिपदिक संज्ञा वक्तुं शक्यते, न क्लेशः। मम तु तथैव ज्ञानम् आसीत्। ओहो, तर्हि यद्यपि समासत्वाद् अत्रापि उपपद समासः भवत्येव खलु? हाँ, भवति। अतः समासत्वादपि प्रातिपदिक संज्ञा वक्तुं शक्यते, किन्तु तत्रापि अर्थवद् इत्यस्य अनुवृत्ति सत्वात् अर्थवत्वं तु अपेक्षते एव। आम् आचार्य। नागेश मते उभय सूत्र साधारणम् अर्थवत्वं तु एतत् संज्ञा फलभूत विभक्तितर समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्व रूपमेव अर्थवत्वं विवक्षितमस्ति। अतः उत्तर सूत्रेपि अर्थवद् इत्यस्य अनुवृत्तेः सत्वात् तत्रापि अर्थवत्वम् एतादृशमेव वक्तव्यम्। सत्यम्। तच्च अर्थवत्वम् इदानीं न संघटते कुंभकार इत्यत्र। कथं न संघटते इति श्वः निवेदयिष्यामि। कालः जातः, अतः यदि जिज्ञासूनां प्रश्नः वर्तते चेत् वदन्तु। मन्येऽहं नास्ति प्रश्नः, अतः समापयामि।
आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। स्वकीयां वाक्पुष्पाञ्जलिं गुरुचरणानां चरणारविन्दयोः समर्प्य अत्रैव विरमामि। सर्वान् विदुषश्च प्रणमामि। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते